श्रीसूर्याष्टकम्। साम्ब उवाच आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्तास्वरथमारूढं प्रचण्डं कश्यपात्मजं। श्वेतपद्माधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महासूरं ब्रह्मा विष्णुमहेश्वरं। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। ब्रह्मितं तेजपुञ्जं च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। बन्धुकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगत्कर्तारं महातेजः प्रदीपनं। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यजगतां नाथ ज्ञानविज्ञानमोक्षदम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। सूर्याष्टकं पठे नित्यं ग्रहपीडाप्रणाशनम्। अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। आमीशं मधुपानं च यः करोति रवेर्दिने। सप्तजन्म भवेद् रोगी प्रतिजन्म दरिद्रता। स्त्रीतैलमधुमांसानि यस्त्यजेत्तु रवेर्दिने। न व्याधिः शोकदारिद्र्यं सूर्यलोकं स गच्छति। ओ श्रीनारद उवाच अनायासेन लोकोऽयं सर्वान् कामान् वाप्नुयात्। सर्वदेवात्मकं चैकं तन्मे ब्रूहि पितामह। ब्रह्मोवाच शृणुदेव मुने सुवत्थं शुद्धं सर्वात्मकं तरुं। यत्प्रदक्षिणतो लोकः सर्वान् कामान् समंश्नुते। अश्वत्था दक्षिणे रुद्रः पश्चिमे विष्णुरास्थितः। ब्रह्मा चोत्तरदेशस्थः पूर्वे त्विन्द्रादिदेवताः। स्कन्धोपस्कन्धपत्रेषु गोविप्रमुनयस्तथा। मूलं वेदः पयो यज्ञः संस्थिता मुनिपुङ्गव। पूर्वादिदिक्षु संयाता नदी नदशरोब्धयः। तस्मात् सर्वप्रयत्नेन यश्वत्थं संश्रयेद् बुधः। त्वं क्षीर्यफलकश्चैव शीतलश्च वनस्पते। त्वामाराध्य नरो विन्द्यात् दैहिकामुष्मिकं फलम्। चलद्दलाय वृक्षाय सर्वदाश्रितविष्णवे। बोधिसत्वाय देवाय यश्वत्थाय नमो नमः। अश्वत्थ यस्मात् त्वयि वृक्षराज नारायणस्तिष्ठति सर्वकाले। अतः श्रुतस्त्वं सततं तरूणां धन्योऽसि चारिष्टविनाशकोऽसि। क्षीरदस्त्वं च येनेह येन श्रीस्त्वां निषेवते। सत्येन तेन वृक्षेन्द्र मामपि श्रीर्निषेवताम्। एकादशात्मरुद्रोऽसि वसुनाथ शिरोमणिः। नारायणोऽसि देवानां वृक्षराजोऽसि पिप्पल। अग्निगर्भः समीगर्भो देवगर्भः प्रजापतिः। हिरण्यगर्भो भूगर्भो यज्ञगर्भो नमोऽस्तु ते। आयुर्बलं यशो वर्चः प्रजा पशुवसूनि च। ब्रह्मप्रज्ञां च मेधां च त्वं नो देहि वनस्पते। सततं वरुणो रक्षे त्वामारादृष्टिराश्रयेत्। परितस्त्वां निषेवन्तां तृणानि सुखमस्तु ते। अक्षिस्पन्दं भुजस्पन्दं दुःस्वप्नं दुर्विचिन्तनं।
शत्रूणां च समुत्थानं यस्वत्थ शमयप्रभो अश्वत्थाय वरेण्याय सर्वेश्वर्यप्रदायिने नमो दुःस्वप्ननाशाय सुस्वप्नफलदायिने मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय वृक्षराजाय ते नमः यं दृष्ट्वा मुच्यते रोगैः स्पृष्ट्वा पापैः प्रमुच्यते यदाश्रयात् चिरञ्जीवी तमस्वत्थं नमाम्यहम् अश्वत्थ सुमहाभाग सुभग प्रियदर्शन इष्टकामांश्च मे देहि शत्रुभ्यस्तु पराभवम् आयुः प्रजां धनं धान्यं सौभाग्यं सर्वसम्पदं देहि देव महावृक्ष त्वामहं शरणं गतः ऋग्यजुः श्याममन्त्रात्मा सर्वरूपी परात्परः अश्वत्थो वेदमूलोऽसा वृषिभिः प्रोच्यते सदा ब्रह्मः गुरुः चैव दरिद्रो व्याधिपीडितः आवृत्य लक्षसङ्ख्यं तत्स्तोत्रमेतत्सुखी भवेत् ब्रह्मचारी हविष्यासि त्वदहशायि जितेन्द्रियः पापोपहत चित्तोऽपि व्रतमेतत्समाचरेत् एकहस्तं द्विहस्तं वा कुर्याद् गोमयलेपनम् अर्चेत् पुरुषसूक्तेन प्रणवेन विशेषतः मौनी प्रदक्षिणं कुर्यात् प्रागुप्तफलभाग् भवेत् विष्णोर्नामसहस्रेण यच्युतस्यापि कीर्तनात् पदे पदान्तरं गत्वा करचेष्टा विवर्जितः वाचा स्तोत्रं मनोध्याने चतुरङ्गं प्रदक्षिणम् अश्वत्थः स्थापितो येन तत्कुलं स्थापितं ततः धनायुषां समृद्धिस्तु नरकात् तारयेत् पितॄन् अश्वत्थमूलमाश्रित्य शाकान्नोदकदानतः एकस्मिन् भोजिते विप्रे कोटिब्राह्मणभोजनम् अश्वत्थमूलमाश्रित्य जपहोमसुरार्चनात् अक्षयं फलमाप्नोति ब्रह्मणो वचनं यथा एवमा सुवासितो सुवत्थः सदा सुवासाय कल्पते यज्ञार्थं क्षेदिते सुवत्थे यक्षयं स्वर्गमाप्नुयात् क्षिन्नो येन वृथा सुवत्थश्चेदिताः पितृदेवताः अश्वत्थः पूजितो यत्र पूजिताः सर्वदेवताः साम्ब उवाच आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते सप्तास्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्माधरं देवं तं सूर्यं प्रणमाम्यहम् लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् त्रैगुण्यं च महासूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् ब्रह्मिदं तेजपुञ्जं च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम् बन्धुकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यजगतां नाथ ज्ञानविज्ञानमोक्षदम् महापापहरं देवं तं सूर्यं प्रणमाम्यहम् सूर्याष्टकं पठे नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् आमीशं मधुपानं च यः करोति रवेर्दिने सप्तजन्म भवेद् रोगी प्रतिजन्म दरिद्रता स्त्रीतैलमधुमांसानि यस्त्यजेत्तु रवेर्दिने न व्याधिः शोकदारिद्र्यं सूर्यलोकं स गच्छति। ओ श्रीनारद उवाच
अनायासेन लोकोऽयं सर्वान् कामानवाप्नुयात् सर्वदेवात्मकं चैकं तन्मे ब्रूहि पितामह। ब्रह्मोवाच शृणुदेव मुने सुवत्थं शुद्धं सर्वात्मकं तरुं यत्प्रदक्षिणतो लोकः सर्वान् कामान् समंस्नुते। अश्वत्था दक्षिणे रुद्रः पश्चिमे विष्णुरास्थितः ब्रह्मा चोत्तरदेशस्थः पूर्वे त्विन्द्रादिदेवताः। स्कन्धोपस्कन्धपत्रेषु गोविप्रमुनयस्तथा मूलं वेदः पयो यज्ञः संस्थिता मुनिपुङ्गव। पूर्वादिदिक्षु संयाता नदी नदशरोब्धयः तस्मात् सर्वप्रयत्नेन यश्वत्थं संश्रयेद् बुधः। त्वं क्षीर्यफलकश्चैव शीतलश्च वनस्पते त्वामाराध्य नरो विन्द्यात् दैहिकामुष्मिकं फलं। चलद्दलाय वृक्षाय सर्वदाश्रितविष्णवे बोधिसत्वाय देवाय यश्वत्थाय नमो नमः। अश्वत्थ यस्मात् त्वयि वृक्षराज नारायणस्तिष्ठति सर्वकाले अतः श्रुतस्त्वं सततं तरूणां धन्योऽसि चारिष्टविनाशकोऽसि। क्षीरदस्त्वं च येनेह येन श्रीस्त्वां निषेवते सत्येन तेन वृक्षेन्द्र मामपि श्रीर्निषेवताम्। एकादशात्मरुद्रोऽसि वसुनाथ शिरोमणिः नारायणोऽसि देवानां वृक्षराजोऽसि पिप्पल। अग्निगर्भः समीगर्भो देवगर्भः प्रजापतिः हिरण्यगर्भो भूगर्भो यज्ञगर्भो नमोऽस्तु ते। आयुर्बलं यशो वर्चः प्रजा पशुवसूनि च ब्रह्म प्रज्ञां च मेधां च त्वं नो देहि वनस्पते। सततं वरुणो रक्षे त्वामारादृष्टिराश्रयेत् परितस्त्वां निषेवन्तां तृणानि सुखमस्तु ते। अक्षिस्पन्दं भुजस्पन्दं दुःस्वप्नं दुर्विचिन्तनं शत्रूणां च समुत्थानं यश्वत्थ शमयप्रभो। अश्वत्थाय वरेण्याय सर्वेश्वर्यप्रदायिने नमो दुःस्वप्ननाशाय सुस्वप्नफलदायिने। मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय वृक्षराजाय ते नमः। यं दृष्ट्वा मुच्यते रोगैः स्पृष्ट्वा पापैः प्रमुच्यते यदाश्रयात् चिरञ्जीवी तमस्वत्थं नमाम्यहम्। अश्वत्थ सुमहाभाग सुभग प्रियदर्शन इष्टकामांश्च मे देहि शत्रुभ्यस्तु पराभवम्। आयुः प्रजां धनं धान्यं सौभाग्यं सर्वसम्पदं देहि देव महावृक्ष त्वामहं शरणं गतः। ऋग्यजुः श्याममन्त्रात्मा सर्वरूपी परात्परः अश्वत्थो वेदमूलोऽसा वृषिभिः प्रोच्यते सदा। ब्रह्मः गुरुः चैव दरिद्रो व्याधिपीडितः आवृत्य लक्षसंख्यं तत्स्तोत्रमेतत्सुखी भवेत्। ब्रह्मचारी हविष्यासि त्वदहशायि जितेन्द्रियः पापोपहत चित्तोऽपि व्रतमेतत्समाचरेत्। एकहस्तं द्विहस्तं वा कुर्याद् गोमयलेपनम् अर्चेत् पुरुषसूक्तेन प्रणवेन विशेषतः। मौनी प्रदक्षिणं कुर्यात् प्रागुक्तफलभाग् भवेत्। विष्णोर्नाम सहस्रेण यच्युतस्यापि कीर्तनात् पदे पदान्तरं गत्वा करचेष्टा विवर्जितः। वाचा स्तोत्रं मनोध्याने चतुरङ्गं प्रदक्षिणम् अश्वत्थः स्थापितो येन तत्कुलं स्थापितं ततः। धनायुषां समृद्धिस्तु नरकात् तारयेत् पितॄन् अश्वत्थमूलमाश्रित्य शाकान्नोदकदानतः। एकस्मिन् भोजिते विप्रे कोटिब्राह्मणभोजनम् अश्वत्थमूलमाश्रित्य जपहोमसुरार्चनात् अक्षयं फलमाप्नोति ब्रह्मणो वचनं यथा। एवमासुवासितो सुवत्थः सदा सुवासाय कल्पते। यज्ञार्थं क्षेदिते सुवत्थे यक्षयं स्वर्गमाप्नुयात्।
छिन्नो येन वृथा सुवत्थश्चेदिताः पितृदेवताः अश्वत्थः पूजितो यत्र पूजिताः सर्वदेवताः